विशिष्टतिथि महोदय, प्राचार्य महोदय, वन्दनीय आचार्यगणा, मम प्रिय भ्राता भगिन्याश्च। अहं सर्वप्रथमम् इदं श्लोकस्य माध्यमेन भारतभूमिश्च वन्दनां करोमि। रत्नाकराथोत्पलां हिमालयकिरीटिनीं रत्नराजेश रत्नाढ्यां वन्दे भारतमातरं, वन्दे भारतमातरम्। अद्य अस्माकं परं सौभाग्यं वर्तते यत् राष्ट्रियस्वतन्त्रायस्य चेतनाप्रतीकः स्वाधीनताकार्यक्रमे वयं सम्मिलिताः। भारतवर्षः विश्वमानचित्रे सर्वश्रेष्ठः राष्ट्रः अस्ति। अयं देशः पूर्वे जगद्गुरु इति नामधेयः विख्यातम् आसीत्। कालान्तरे अस्माकं विद्वेषकारणात् वैदेशिकाः जनाः अत्र आगत्य स्वकीयसाम्राज्यं स्थापितवन्तः। अस्य राष्ट्रस्य आर्थिकं, सांस्कृतिकं, सामाजिकं च शोषणं कृतवन्तः। परिणामस्वरूपेण 1857 ख्रीष्टाब्दे प्रथम